स्वस्तिं भवन्तो ब्रुवन्तो हृद्यतां वृद्धिः समृद्धिः पुण्याः समृद्धिः प्रियतां भगवान् प्रजापतिः। ओम शांतिः अस्तु पुष्टिः अस्तु वृद्धिः अस्तु समृद्धिः अस्तु आयुष्यम् अस्तु आरोग्यमस्तु अचल ऐश्वर्यमस्तु आग्नेयामित्पापं तत्परिहतमस्तु ईशान्यां बहिर्देशे अरिष्टनिरसनमस्तु सर्वशोभनमस्तु सर्वाः संपदः सन्तु। ओम शांति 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 ओम शांति अक्षंद्रेयल्लि शांति अस्तु। ओम पुष्टिः ఒక్కొక్కసారి पुष्टिः अस्तु మీ ఆయన ముట్టుకోండి చాలు। वृद्धिः अस्तु समृद्धिः अस्तु आयुष्यम् अस्तु आरोग्यम् अस्तु अचल ऐश्वर्यम् अस्तु आग्नेयामित्पापं तत्परिहतमस्तु सर्वशोभनम् अस्तु सर्वाः संपदः सन्तु। ओम शांति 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 मళ్ళీ తీసుకోండి। ओम इमं मे वरुण చేతులు పెట్టుకోండి। इमं मे वरुण सुदीहवम् अद्यासं मृडया त्वामवश्युः आचके तत्त्वाजामि ब्रह्मणा वन्दमानः तत् आशा आस्ते यजमानः अविर्भिः अगेडमानः वरुण इह भोजि उरुषकं समानः आयुप्रमोषीः अस्मिन् कुम्भे सकलतीर्थाधिपतिं वरुणं पापकावलने वल्गीयन्ति ध्यायामि वरुणमावाहयामि। ओम वरुणाय नमः वरुणाय नमः। ओम गंगे जयमुने दैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरु अस्मिन् कुम्भे सप्त जीवनदीं ध्यायामि आवाहयामि आसनं समर्पयामि। ओम सहस्रशी अक्षन्ति सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रवाद सा भूमिं विश्वतो वृत्वा तिष्ठद्दशाङ्गुलम्। ओम महाविष्णुनारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ओम महादेव्यै च विद्महे विष्णुपत्न्यैश्च धीमहि तन्नो लक्ष्मी प्रचोदयात्। अस्मिन् कुम्भे लक्ष्मीनारायणं ध्यायामि आवाहयामि आसनं समर्पयामि। ओम यजमानस्य कुलदेवता ग्रामदेवता इष्टदेवतां ध्यायामि आवाहयामि आसनं समर्पयामि। ओम वरुणाय नमः इदमर्घ्यं समर्पयामि। वरुणाय नमः वरुणाय नमः पाद्यं पाद्यं समर्पयामि। वरुणाय नमः आचमनीयं समर्पयामि। वरुणाय नमः स्नपयामि स्नानानन्तरमाचमनीयं वस्त्रोत्तरीय आचमनीयं समर्पयामि। वरुणाय नमः। ओम गन्धपुष्पधूपदीपालङ्काराक्षतान् समर्पयामि अक्षतरेण। ओम वरुणाय नमः पुष्पैः पूजयामि पूर्वार्चने। ओम वरुणाय नमः। ओम प्रचेतसे नमः। ओम स्वरूपिणे नमः। ओम तीर्थराजाय नमः। ओम महरवाहनाय नमः। ओम जलाधिपाय नमः। ओम मृत्युञ्जयाय नमः। ओम सर्वपापहराय नमः। ओम अमृतकलशहस्ताय नमः। ओम सर्वमङ्गलदायकाय नमः। वरुणाय समुद्रराजाय पुण्डरीकाक्षाय नमः। नानाविधपरिमलपत्रपुष्पाणिकं समर्पयामि। वरुणाय नमः धूपं समर्पयामि। धूर्वसी धूर्वधूर्वन्तं धूर्वतयोस्मान् धूर्वन्तं धूर्वयं वयं धूर्वामः वन्देवानामसि। वरुणाय नमः धूपानन्तरमाचमनीयं समर्पयामि। ओम भूर्भुवस्वः। ओम भूर्भुवस्वः। वरुणाय नमः इदं विशेषतः कदलीफलं नानाविधफलानि निवेदयामि। ओम प्राणाय स्वाहा पाणाय स्वाहा व्यानाय स्वाहा उधानाय समानाय ब्रह्मणे स्वाहा। अनेकफलानि समर्पयामि। ताम्बूलसहिता दक्षिणां समर्पयामि। वरुणाय नमः वरुणाय नमः। ओम सुवर्णपुष्पदक्षिणां समर्पयामि। ओम पुण्याः जपकर्मणि सर्वेभ्यः ब्राह्मणेभ्यो नमः। ओम ओम तदिग्रावण्णोकार्षं जिष्णोरस्य वाजिनः दुर्विणोमुखागरते प्रण आयुहुं बुदार्शते आपोहिट्टामयोपवस्थानवूर्धे तथातनामहेरणाय चक्षसे योवस्यवतमोरसः तस्य बाजे देहणः औषधीरिव मातरः तस्मारङ्ग